परमेश्वरी भक्तानाम् इष्टदे मातः अभिरामी नमोऽस्तुते। चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देवी जगन्मातः अभिरामी नमोऽस्तुते। सुधा गणेश श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। कल्याणी मङ्गलं देहि जगन्मङ्गलकारिणी ऐश्वर्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजगिरे अभिरामी नमोऽस्तुते। राजीवलोचने पूर्वी गणेशस्कन्दजननी वेदरूपे धनीश्वरी विद्यां च देहि मे कीर्तिम् अभिरामी नमोऽस्तुते। सुवासिनी प्रिये माता सौमङ्गल्यविवर्धिनी माङ्गल्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। मार्कण्डेय महाभक्त सुब्रह्मण्य सुपूजिते श्रीराजराजेश्वरी त्वं हि अभिरामी नमोऽस्तुते। सौनिध्यं कुरु कल्याणी मम पूजा गृहेषु मे दिव्ये दीपे तथा पुष्पे हरिद्रा कुङ्कुमे नमः। अभिराम्या इदं स्तोत्रं यः पठेत् शक्तिसन्निधौ आयुर्बलं यशो वर्चो मङ्गलं च भवेत् सुखम्।